ॐ श्रीगुरुभ्य ॐ नमः ॐ नमो भगवते वासुदेवाय श्रीमद्भागवतं हृदियस्कन्ध अथ षष्ठोऽध्याय ऋषिरुवाच इदि तासां स्वशक्तीनां सदीनाम् असमेत्य सा प्रसुप्तलोकतन्त्राणां निशाम्यगदिमीश्वर कालसंज्ञां तदा देवीं बिभ्रच्छक्तिमुरुक्रमा त्रयोविंशतितत्त्वानां गणं युगपदाविशत् सोऽनुप्रविष्टो भगवांश्चेष्टारूपेण तं गणं भिन्नं संयोजयामास सुप्तं कर्म प्रबोधयन् प्रबुद्धकर्मा देवेन त्रयोविंशति गो गण प्रेरितोऽजनय स्वाभिर्मात्राभिरधिपूरुषम् परेण विशदासोऽस्मिन् मात्रया विश्वसृगण चुक्षुभान्यून्यमासाद्य यस्मिन् लोकाश्चराश्चरा हिरण्मयः स पुरुष सहस्रपरिवत्सरान् आण्डकोश उवासात्सु सर्वसत्त्व बृंहितः तवै विश्वसृजां गर्भो देवकर्मात्मशक्तिमान् विवभाजात्मनात्मानम् एकधा दशधा त्रिधा एष ह्यशेषसत्त्वानाम् आत्मांशः परमात्मना आध्योऽवतारो यत्रासौ भूतग्रामो विभाव्यते साध्यात्मसाधिदैवश्च साधिभूत इति तृधा विराट्प्राणो दशविधा एकधा हृदयेन च स्मरन् विश्वसृजामीशो विज्ञापिधमथोक्षजा विराजमदपत्सेन तेजः सैषां विवृत्तये अथ तस्यापि तप्तस्य कदिचायधनानि हा निरभिद्यन्तदेवानां तानि मेकददः शृणु तस्य अग्निरास्यं निर्भिन्नं लोकपालो विषत्पदं वाजा स्वांशेन वक्तव्यं ययासौ प्रतिपद्यते निर्भिन्नं तालुवरुणो लोकपालो विशद्धरी जिघुयांशेन चरस यहास प्रतिप्यदे निर्भिनौना विष्णुरा विशदेन गतिपत्ति भविन्नेक्षिणी तो लोकबालाशत्पो चक्षुषाशेनूं प्रतिपत्ति भवत् నిర్భిన్య చర్మాణి పాలోవిశ ప్రాణీనాశైన సంస్పర్శం ఏనా సౌ ప్రతిపద్యే కర్ణవస్య వినిర్భిన్నీష్ణ్యం స్వం వివిశుద్దిశ స్తత్రీణ శబ్దశ సిద్ధిం యొన ప్రపద్యే सो तो जमस्यविनिर्भिन्नं विवेशो दिश्यमोषधी अम्सेना रोमा भी कंडुम याहिरा साऊ प्रदीपद्यदी मै ट्रम्तस्यविनिर्भिन्नं सो दिश्यम का उभा विशर रेदा साम्सेना एना सावा विनिर्भिन्नं मित्रो लोके सा विशर पायुनाम्सेना एना साऊ विसर्गं પ્રતિપદ્ય હસ્તાવસ્ય વિદ્ર સર્પ નિરાશદ વાર્તયાશે પુરૂષો યુદ્ધિ પ્રબધ્ય પાદવેશો વિષ્ણુરાવિશ વ્યક્ત્યાસો યયા પ્રાપ્ય પ્રબધ્ય બુદ્ધિ ચાચ્ય વિગીશોધિષ્ણ્યમાશદ बोथेनाशेन बोधव्य प्रतिपत्ति भवि हृदय चा निर्भि चंद्रमा विशत् मनस येनासौ विक्रिया प्रतिप्य चास्य निर्णनम अभिमानो विशत् कर्मणां कर्मणशन येनासौ कर्तव्यं प्रतिपद्यते तत्त्वं चास्य विनिर्भिन्नं महान्दिष्ण्यमुपाविश चित्तेनां शेन येनासौ विज्ञानं प्रतिपद्यते चेष्णोऽस्य ध्यौर्धरा पद्भ्यां खं नाभेरुदपद्यथा गुणानां वृत्तयो येषु प्रदीयन्ते सुरादय शेषणोऽस्य ध्यौर्धरा खं नाभेरुदपद्यता गुणानां वृत्तयो येषु प्रदीयन्ते सुरादय आत्यन्तिकेन सत्त्वेन दिवं देवा प्रभेदिरे धरां रजस्वभावेन वणयो ये च ताननु තීයේන ස්ොභාාවේෙන පගවන්න අභිමාශ්‍රදා උපයෝරන්දරම් යෝම ඒ දුද්‍ර පාක්ශදාම් ගෙන මකටෝවර්ත දබ්‍රක්ම පුරුෂෂ්‍යකුරු දොහ. යස්තුූන් මකත්තුවත් වර්ණාන මුක්්‍යෝපුූ ද්‍රාහමණෝගුරු. ബാഹുഭ്യോ വർതക്ഷത്രം ക്ഷത്രീയസ്ത്രത യോജാസ്രായ വർ പൗരുഷ കക്ഷിശോ വർന്ദ തോർവോർകൃത്തികരിഭോ വൈശ്യതുദ്ഭവോ നൃണാം യസ്സമവർത്ത पद्भ्यं भगवतो यज्ञे शुश्रूषा धर्म सिद्धये तस्यां जातपुरा शूद्रो यत्प्रीत्या तुष्यदे हरि ये देवर्ना स्वधर्मेण यजन्ति स्वगुरुं हरिं श्रद्धयात्मविशुद्ध्यर्थं यज्जाता सह वृत्तिभिः एदक्षत्तर्भगवतो दैवकर्मात्मरुपिना क्रद्दध्यात् उपाकर्तुं योगमायाबलोदयम् अथा विकीर्तयाम्यङ्ग यथा मदि यथाश्रुतं कीर्तिं हरिः स्वां सत्कर्तुं निरमण्यभिधासदीं एकान्तलाभं वदसो नुपुंसां शुश्लोगमौलेर्गुणवादमाहु ശ്രുതിഷ വിദ്യുദ്ധിവാൃതാ കഥസംപ്രയോഗം आत्मनो वसिदो वत्स महिमा कविनादिना संवत्सर सहस्रान्धे धिया योगविपक्वया अधो भगवतो माया मायिनामभिमोहिनी यत् चात्मवत्मात्मा न वेद किमुदा परे यदो प्राप्य निर्वर् येतो प्राप्य निवर्तन्ते वादस्य मनसा सह हसं चान्य इमे देवा तस्मै नमः नमा श्रीहरये नमा इति श्रीमद्भगवदे महापुराणे पारमहसंश्याम संचिதாய तृतीय स्कन्धे षष्ठोध्याये सर्वत्र गोविंद नाम संकीर्तनं गोविंद गोविंद हरि ओम